गोविंद गोविंद महाविष्णुस्य प्रवर्तमानः आद्यब्राह्मणः सेतवराकले वैवस्वनन्त्रे कलिगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे आग्नेयप्रदेशे कृष्णाकावेर्यो मध्यदेशे समस्ता देवता ब्राह्मणा हरिहरसन्निधौ अस्मिन्नुत्तमाने व्यवहारिक प्रभवादि षष्ठी संवत्सराणां मध्ये क्रोधिनाम संवत्सरे दक्षिणायणे शरद्धरतो कार्तीकमासे शुक्लपक्षे नवम्यां धनिष्ठा नक्षत्रयुक्तायां मंदवासरायुक्तायां राजा राष्ट्र अभिवर्धर्थं लोकक्षेमाभिवर्धर्थं अस्य यजमानस्य पेरु गोत्रं मनसुलो अनुकोंడి సార్ गोत्रस्य नामधेयस्य पत्नी समेतस्य पुत्रस्य सपुत्रकस्य सबान्धकस्य क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवर्धर्थं सकल कार्य अनुकूल सिद्ध्यर्थं श्री पद्मावती समेत श्री श्रीनिवास स्वामिनः कल्याणोत्सव आचार्यमुखेन अद्य करिष्ये गोविंद लक्ष्मी रमण गोविंद गोविंद
पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तस्वधमाद्येषु मयग्स्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतापरी यज्ञियेमा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगुं रसं सर्पगुं सपूतमश्नाति सदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगुं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। शान्तिः भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनूभिः क्षेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्तवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामुपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च देवीः पर्जन्यसूपरीः सृष्टिमपारघम् अपाक्षामपचावक्तिम् उपदेवीरितोहिता उद्धं देवीरतीताजुष्ट भुवनं देवसूपरीः आदित्यानदितिं देवीम् योनिनोर्ध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः समृद्धीका सरस्वती आते व्योमसन्दृशी स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यो मरीचिमादत्ते सर्पस्मात् भुवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीवप्रभवात् काचित् अक्षय्यात्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सौरुस्सती न निवर्तते एवं नानासमुत्थानाः
कालाः संवत्सरग्विष्टिताः अनुशश्च महशश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः पूरुः सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधितत्वः प्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगं हि शिरो नानामुखे कृत्स्नन्तदृतुलक्षणम् उभयतः सप्ते इन्द्रियाणि जल्पितं त्वे वदिष्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यस्य जपन्ते अन्यते सुरूपे अहनीद्यौरिवासि विश्वाहिमाया अवसि स्वधावः भद्राते पूषन्निहरातिरस्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमगं रूपं योऽस्य महानर्थ उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात् साकञ्जानागं सप्तथमाहुरेकजं षडुद्यमाऋषयो देवजा इति तेषामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि रूपशः तोनुमर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्यादिसखिविदगं सखायं न तस्य वाच्यपि भागो अस्ति यदीगं शृणोच्चलकगं शृणोति न हि प्रवेदसुकृतस्य पन्थानिति ऋतुरुऋतुनानुद्यमानः विननादाभिधावः षष्टिश्चत्रिगंशकावल्गाः शुक्लकृष्णौ च षाष्टिकौ सारागवस्त्रैर्जलदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनादयतेत्यन्यान् अमोघश्च परिरक्षतः एतावाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूना अन्तन्निबोधत शुक्रवासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगं सर्वां ज्योतिषा अप्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्याना अन्निबोधत संवत्सरीनं कर्मफलं वर्षाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन अव्यथयन्निव रुरुदक्ष इव दृश्यते हलादयते यज्ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी या वै प्रजाभ्रग्विष्यन्ते संवत्सरात्ताभ्रग्विष्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव प्रसन्ने कनीनिके आङ्क्ते चाद्गणन् नास्ति विभूना अन्तन्निबोधत कनकाभानि वासागुंसि अहतानि निबोधत अन्नमश्नीतमृद्मीत अहं वो जीवनप्रदः एतावाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधून्वन्तोऽभिघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेः अपद्भस्तैर्वस्तिवर्णैरिव शिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्येव लोहिनी हेमतश्चक्षुषी विद्यात् अक्ष्णयो ओह क्षिपणोरिव दुर्भिक्षन् देवलोकेषु मनूनामुदकं गृहे एतावाचः प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वै ईक्षत इह जीविकामपरिपश्यन् तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्म सप्रथा आवृणे अतिताम्रानिवासागुंसि अष्टिवज्रिशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृक्कच्छ न विद्यते दिव्यस्यैका धनुराग्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्जामछिनत्स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव संयोर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुराग्निः शिर उत्पिपेष सप्रवर्ग्यो भवत् तस्माद्यः सप्रवर्गेण यज्ञेन यजते
रुद्रस्य सशीलः प्रतिदधाति नैनगं रुद्र आदिको य एवं वेद अत्यूर्ध्वाक्षोतिरश्चात् शिशिरः प्रदृश्यते नैव रूपं न वासा गुंसि न चक्षुः प्रतिदृश्यते अन्योन्यन्तु न हि ग्स्रातः सतस्तद्देवलक्षणं लोहितोक्षिशारशीर्ष्णिः सूर्यस्योदयनं प्रति त्वङ्करोषिण्यञ्जलिकां त्वङ्करोषि निजानुका मे एण्यञ्जलिका अमीवाचमुपासतामिति तस्मै सर्वर्तवो नमन्ते मर्यादाकरत्वात् प्रपुरोधा ब्राह्मण आप्नोति य एवं वेद स खलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सत्त्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुंशुमतीमतिष्ठते यानः कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रः शच्याधमन्तम् उपस्नुहितं रमणामथद्रामिति एतयैवेन्द्रः सलावृत्या सह असुरान् परिपृच्छति पृथिव्यगुंशुमती तामन्वस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्या अन्ते वासिनौ अन्योन्यस्मै इदृह्याता यो दृश्यति भ्रश्यते स्वर्गाल्लोकात् इत्युर्तुमण्डलानि सूर्यमण्डला अन्याख्यायिकाः अत ऊर्ध्वगं सनिर्वचनाः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कश्यपरोचनावत् इन्द्रियावत् पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिताः सप्तसाकं तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपाज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति हस्ताकर्मकृति वैवं तानो जीवानि अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वाध्यायनः सप्तकर्णश्च प्लाक्षिः भानुश्रविक एव नौ कश्यपति उभौ वेदयिते न हि शेकुमिव महामेरुं गन्तुम् अपश्यमहमेतत्सूर्यमण्डलं परिवर्तमानं गार्ग्यः प्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपटरपतङ्गानिहने तिष्ठन्नातपन्ति तस्मादिह तत्रितपाः अमुत्रेतरे तस्मादिह तत्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पथिभिर्दक्षिणावान् ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तर्त्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोतारदित्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतूं करोति एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतकं शतं भूमिः उत स्युः नत्वा वज्रीं सहस्रगं सूर्या आह अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्चेति वेदमभ्रन्निविशते वायगं संवत्सरो मिथः वाहक्वेयं देवरात्री त्वमासाऋतवश्रिताः अर्धमासा मुहूर्ताः निमेषास्त्रुटिभिः सह त्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्रा अन्यपः प्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ चरोदसी किग्स्विदत्रान्तराभूतं येने मे विधृते उभे विष्णुना विधृते भूमि इति वत्सस्य वेदना इरावती धेनुमतीः भूतं सूयवसिनी मनुषे दशस्ये यष्टब्धाद्रोदसी विष्णवे ते दाधर्थपृथिवीमभितो मयूखैः
किं तद्विष्णोर्बलबाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः तेजति रोदसी उभे वाताद्विष्णोर्बलबाहुः अक्षरा अद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणम् पृच्छामि त्वापरं मृत्युम् अवमं मध्यमं च तुं लोकं च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युम् अवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युम् पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वे एत्था ततो गृहान् कश्यपादुदिताः सूर्याः पापान्यघ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपाण्यपादके शासः तत्र ते यो निजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अद्यमानाः स्वकर्मभिः आशातिकाः कृमय इव ततः पूजन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कश्यपस्यातिथिः सिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः इषिरः दीर्घश्रुत्तमः इन्द्रस्य घर्मो अतिथिरिति कश्यपः पश्यको भवति यत्सर्वं परिपश्यतीति सौक्ष्म्यात् अथाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन जसुपथा राये अस्मान् विश्वानि देववयुनानि विद्वान् योध्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नम उक्तिं विधेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिराधाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्टो वसवः क्षिता इति यथत्वेवाग्नेरर्चिर्पर्णविशेषाः नीलार्चिश्च पीतकार्चिश्चेति अथवा योरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाना व्यवदाताः याश्च वासुकिवैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासः पाराशर्यः विद्युद्वधमेवाहं मृत्युमयि इच्छमिति तत्त्वकामकं हन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राटे अङ्घारिर्बम्भारिः हस्तस्सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान्सु ऊर्यवर्चाः कृतिरित्येकादशगन्धर्वगणाः देवाश्च महादेवाः तस्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमेभ्यो मन्निति वाचो विशेषणम् अथ निगदव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसौधूपयः शापयो गृहमेधा आश्चेत्येते ये चेमेषिमि विद्विषः पर्जन्याः सप्तपृथिवीमभिवर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपतीताः सप्तभिर्वातैरुदीरिताः अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं यमदग्निमकुर्वत यमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावता शिवा नः प्रदिशोदिशः तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं
शन्नो अस्तु द्विपदे शञ्चतुष्पदे सोमपा असोमपा इति निगदव्याख्याताः। ध्याया भूमिः पतिर्व्योम मिथुनन्त अथुर्यथुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यत् इषुरूपे अहनीद्यौरिवस्थः विश्वाहिमाया अवथस्वधावन्तौ भद्रा वा अम्पोषणा विहरातिरस्तु वासात्यौचित्रो जगतो निधानौ या वा भूमि चरथः सगुंसखायौ तावश्विना रासभा अश्वाहवं मे शुभस्पति आगतगुं सूर्यया सह तिग्रोहभुज्युमश्विनोदमेघे यजिन्न कश्चिन्ममृवा अवाहाः तमोहथुर्नौभिरा आत्मन्वतीभिः अन्तरिक्षप्रुड्भिरपोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्या भुज्युमोहथुः पतङ्गैः समुद्रस्य धन्वन् आर्द्रस्य पारे त्रिभिरथैः शतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्नातिशाम्बरः आपपूरुषम्बरश्चैव सवितारे पशोऽभवत् जगं सुतृप्तं विदित्वैव बहुसोमगिरं वशी अन्वेति तुग्रो वक्रियान्तं
आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोद्योत्योतः वाचोगाः पिपाति तत् स तद्गोभिस्तवात्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौ स्थो अश्विना ते एतेद्युः पृथिव्योः अहरहर्गर्भं दधाथे तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नोऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च नीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगं रात्रिगर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणम् यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् प्रजयिष्णुः प्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तञ्चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषा प्रत्नो अभिरक्षति व्रतं महः समुद्रं वरुणस्तिरो दधे धीरा इच्छे कुर्धरुणेष्वारभम् पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्न तदामो अश्नुते श्रुता स इद्वहन्तस्तत्समाशत ब्रह्मा देवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च यत् सर्वे त्रयो अगस्त्यश्च नक्षत्रैः शङ्कृतो वसन् अथ सवितुष्यावाश्वस्यावर्तिकामस्य अमीयऋक्षा निहिता स उच्चा नक्तन्ददृष्टे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकषच्चन्द्रमा नक्षत्रमेति तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगं सर्वधातमं तुरम्भगस्य धीमहि अपागूहत सविता त्रिभीन् सर्वान् दिवो अन्धसः नक्तन्तान्यभवन् दृशे अस्थियस्थना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसकं पुमागस्त्रियस्मि स्थावरोऽस्म्यथ जङ्गमः यजे यक्षियष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनुबन्ध्योऽस्म्यहं विभुः स्त्रियः सतीः ता उमे पुगुंस आहुः पश्य दक्षण्वान् न विचेतदन्धः कविर्यः पुत्रः स इमाचिकेत यस्ता विजानात् सवितुः पिता सत् अन्धो मणिमविन्दत् तमनङ्गुलिरावयत् अग्रीवः प्रत्यमुञ्चत् तमजिह्वा असश्चत ऊर्ध्वमूलमवाक्षाखं वृक्षं यो वेद सम्प्रति न स जातु जनश्रद्दध्यात् मृत्युर्मामारयादितिः हसितगम् उरुदितं गीतं वीणापणवलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि तत् अतृष्यग्यस्त्रिष्यध्यायत् अस्माज्जाता मे मिथुचरन् पुत्रो निरृत्या वै देहः अचेता यश्च चेतनः सतं मणिमविन्दत् सोऽनङ्गुलिरावयत् सोऽग्रीवः प्रत्यमुञ्चत् सोऽजिह्वो असश्चत नैतमृषिं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् इथौ चरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्नेरथं तिष्ठ एका आश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजिगतिं विभो नरिष्यति न व्यथते नास्याच्छो यातु सज्जति यच्छ्वेता अण्रोहितागिश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया च दशभिश्च स्वभूते
द्वाभ्यामिष्टये विगुंशत्या च तिसृभिश्च वहसे त्रिगुंशता च नियुद्भिर्वाय विहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधम सन्धम आदित्ये चन्द्रवर्णाना गर्भमाधेहि यः पुमान् इतस्तिक्तगं सूर्यगतं चन्द्रमसेरसङ्कृधि वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मा त्वा केचिन्निये मुरिन्न पाशिनः दधन्वे बता इहि मा मन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मा केचिन्निये मुरिन्न पाशिनः निधन्वे बताम् इमि अणुभिश्च महद्भिश्च निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुक् अग्निर्बिभ्राष्टिवसनः वायुश्वेतसिकद्रुकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषनश्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारा कौशिकब्राह्मणगौतमब्रुवाना अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डहस्ताः खादद्गतः इतो रुद्राः पराङ्गताः उक्तग्स्थानं प्रमाणं च पुरहित बृहस्पतिश्च सविता च विश्वरूपैरिहागताम् अथेनोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेषो वासागुंसि च कालावयवानामितः प्रतीच्या वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रौहिणो मीमागुंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदरनमसि ब्रह्मण उदीरनमसि ब्रह्मण आस्तरनमसि ब्रह्मण उपस्तरनमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न चामृत्युरघाहरत् अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न चामृत्युरघाहरत् अष्टयोनीमष्टपुत्राम् अष्टपत्नीममून्दिवम् अहं वेद न मे मृत्युः न चामृत्युरघाहरत् सुत्रामानं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना आह अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परि देवाम् उपप्रैत् सप्तभिः परामार्ताण्डमास्यत् सप्तभिः पुत्रैरदितिः उपप्रैत् पूर्व्यं युगम् प्रजायै मृत्यवेतत् परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च अर्यमा च अगंशश्च भगश्च इन्द्रश्च विवस्वागुश्चेत्येते हिरण्यगर्भो हगंसः शुचिषत् ब्रह्मजज्ञानन्तदित्पदमिति गर्भः प्राजापत्यः अथ पुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजाया मा पशूनां मा मम प्राणानादायोदगाः
असौयोऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मामम प्राणानादायास्तङ्गाः असौय आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामा पशूनां मामम प्राणैरापूरिष्ठाः असौयो पक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामा पशूनां मामम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसर्पतमोत्सृपत मे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपतमोत्सृपत इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपतमोत्सृपत अयगं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपमोत्सृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपमोत्सृप यगं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मामम प्राणैरपप्रसृपमोत्सृप ॐ भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगं रीढ्वम् अथादित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्थाने स्वतेजसा भानि रुद्राणामादित्यानागुस्थाने स्वतेजसा भानि आदित्यानामादित्यानागुस्थाने स्वतेजसा भानि सतागं सत्यानाम् आदित्यानागुस्थाने स्वतेजसा भानि अभिधून्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागुस्थाने स्वतेजसा भानि प्रभूणामादित्यानागुस्थाने स्वतेजसा भानि श्वेषा अन्देवानाम् आदित्यानागुस्थाने स्वतेजसा भानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः तस्मयो वो मिथुनं मानो मिथुनगं रीढ्वम् आरोगस्य स्थाने स्वतेजसा भानि भ्राजस्य स्थाने स्वतेजसा भानि पटरस्य स्थाने स्वतेजसा भानि पतङ्गस्य स्थाने स्वतेजसा भानि स्वर्णरस्य स्थाने स्वतेजसा भानि ज्योतिषीमतस्य स्थाने स्वतेजसा भानि विभासस्य स्थाने स्वतेजसा भानि कश्यपस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगं रीढ्वम् अथ वायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागं रुद्रानागस्थाने स्वतेजसा भानि यवदातानागं रुद्रानागस्थाने स्वतेजसा भानि वासुकिवैद्युतानागं रुद्रानागस्थाने स्वतेजसा भानि रजतानागं रुद्रानागस्थाने स्वतेजसा भानि परुषानागं रुद्रानागस्थाने स्वतेजसा भानि श्यामानागं रुद्रानागस्थाने स्वतेजसा भानि कपिलानागं रुद्रानागस्थाने स्वतेजसा भानि अतिलोहितानागं रुद्रानागस्थाने स्वतेजसा भानि ऊर्ध्वानागं रुद्रानागस्थाने स्वतेजसा भानि अवपतन्तानागं रुद्रानागस्थाने स्वतेजसा भानि वैद्युतानागं रुद्रानागस्थाने स्वतेजसा भानि संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत्
సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాదిస్తేజస్వానాతపద్యస్తపన్నభితపన్ రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. లక్ష్మీనారాయణులే లలనయు నీవును. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. లక్ష్మీనారాయణులే లలనయు నీవును. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. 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 రిమపమప పనిపమప రిమపమప పనిపమప నిసనిసని మపని నిస. చూపులు చూపులు మీకు సూసకము బాసికము. రూపచన్ను గొప్పలివి బోధగుండలు. చూపులు చూపులు మీకు సూసకము బాసికము. రూపచన్ను గొప్పలివి బోధగుండలు. తీపుల మోవితేనెలు తీరని మధుపర్కములు. తీపుల మోవితేనెలు తీరని మధుపర్కములు. దాపుగా పెండ్లి ఆడరయ్యా తగుదగు మీకును. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. లక్ష్మీనారాయణులే లలనయు నీవును. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. పాడెదమిదనేము. మాటలు మీకిద్దరికి మదన మంత్రములు. నేటి తలబాలు మీలో మించు నవ్వులు. మాటలు మీకిద్దరికి మదన మంత్రములు. నేటి తలబాలు మీలో మించు నవ్వులు. కాటమైన పులకలు కప్పుర వసంతాలు. ఘాటమైన పులకలు కప్పుర వసంతాలు. నీటున పెండ్లి ఆడరయ్యా నెరవేరే మీకును. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. లక్ష్మీనారాయణులే లలనయు నీవును. లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదనేము. పాడెదమిదనేము.
మీకు కందువ పెండ్లి చవికే ఆగిన కోరికలే పావకోళ్ళు ఔగిలి కౌగిలి మీకు కందువ పెండ్లి చవికే ఆగిన కోరికలే పావకోళ్ళు ఆగిన శ్రీ వెంకటేశ అలమేలంగని अग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अजिरा प्रभव उपदिश्यस्य स्थाने स्वतेजसा भानि वैश्वानरस्य परदिश्यस्य स्थाने स्वतेजसा भानि नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पंक्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भानि विसर्पिण उपदिश्यस्य स्थाने स्वतेजसा भानि ओं भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगं रीढ्वं दक्षिणपूर्वस्यान्तिषि विसर्पि नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पि नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यान्तिषि विषादी नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्नः परिपाहि
आयस्मिन् सप्तवासवा इन्द्रियाणि शतक्रतविद्येते इन्द्रघोषावो वसुभिः पुरस्तादुपदधता मनोजवसो वः पितृभिर्दक्षिणत उपदधता प्रचेतावो रुद्रैः पश्चादुपदधता विश्वकर्मा व आदित्यैरुत्तरत उपदधता त्वष्टावो रूपैरुपरिष्टादुपदधता संज्ञानं वः पश्चादिति आदित्यः सर्पोऽग्निः पृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्येव एवाह्यग्ने एवाहि वायो एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया वायुवश्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वाय मे सुत महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वाय मे सुत अपाश्नुष्टिमपारक्षः अपाश्नुष्टिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवीरजितागिश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत ॐ सप्तते अग्ने समिधः सप्तजिह्वाः सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयोनीरापृणस्वाघृतेन इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्विप्रासो विपण्यवो जागृवागं सस्समिन्धते विष्णोर्यत्परमं पदम् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
ముచ్చటలాడినది ఎక్కువలంటు చులోలో ఎనసి ఉన్నది చెక్కు చెక్కు గదించి జిగి పులకించినది చెక్కు చెక్కు గదించి జిగి పులకించినది చిక్కించి కమలాదేవి శ్రీ నరసింహుని ఎటువంటి మోహమో ఈ పెకునాథుని మీద ఘటించినిద్దరికి కందువ వేడుకలు ఎటువంటి మోహమో ఆ కనుసన్న చేసినది కాగిట నించినది అనివారతులను దక్కగొన్నది కనుసన్న చేసినది కాగిట నించినది అనివారతులను దక్కగొన్నది జనకి అహోబలాన శ్రీ వెంకటాద్రి మీద
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ